नमः सर्वेभ्यः। लघुसिद्धान्तकौमुद्याः अस्मिन् वर्गे सर्वेषां स्वागतम्। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्। स्तोश्चुनाश्चुः ष्टुनाष्टुः न पदान्ताट्टोरनां तोषि शात् यरोनुनासिकेनुनासिको वा अचोरहाभ्यां द्वे अनचि च नादिन्याक्रोशे पुत्रस्य शरोचि त्रिप्रभृतिषु शाकटायनस्य सर्वत्र शाकल्यस्य दीर्घादाचार्याणां झलाञ्जश्झषि अभ्यासे चर्च खरि च वावसाने अणोप्रगृह्यस्यानुनासिकः अनुस्वारस्य ययि परसवर्णः वा पदान्तस्य तोर्लि उदस्थास्तम्भोः पूर्वस्य झयोः अन्यतरस्यां षष्ठोटि हलोयमाञ्यमि लोपः झरोझरि सवर्णे उदात्तादनुदात्तस्य स्वरितः नोदात्तस्वरितोदयमगार्ग्यकाश्यपगालवानाम् अ अ लघुसिद्धान्तकौमुद्याः हल् सन्धि प्रकरणे अस्माभिः 8 सन्धयः एतावता अधीताः। झलाञ्जशोन्ते खरि च इत्यनेन जष्ट्वचर्त्वे ज्ञाते। स्तोश्चुनाश्चुः ष्टुनाष्टुः इति श्चुत्वस्य ष्टुत्वस्य च विधायकं सूत्रम्। तत्र निषेधसूत्राणि अपि स्मर्तव्यानि। न पदान्ताट्टोरनां तोः षि शात् इति। ततः यरोनुनासिकेनुनासिको वा इत्यनेन अनुनासिकसन्धिः विधीयते। अनुनासिके परे वर्गीयव्यञ्जनानाम् अनुनासिकवर्णः आदेशः भवति। प्रत्यये भाषायां नित्यं। यदि अनुनासिकादिः प्रत्ययः भवति तर्हि नित्यः अनुनासिकसन्धिः, अन्यत्र तु विकल्पेन भवति। परसवर्णसन्धेः एकं सूत्रम् अपि ज्ञातं, तोर्लि इति। तवर्गस्य लकारे परे परसवर्णः लकारः आदेशः भवति। अनुनासिकस्य नकारस्य अनुनासिकलकारः आदेशः, अन्यत्र तु केवललकारः। ततः गतवर्गे पूर्वसवर्णसन्धेः एकं सूत्रम् अधीतम्, उदस्थास्तम्भोः पूर्वस्य इति। उदः परयोः स्था स्तम्भोः पूर्वस्य पूर्वसवर्णः आदेशः भवति इति सूत्रार्थः। तत्र आन्तरतम्यम् आश्रित्य बाह्यप्रयत्नसाम्यम् अवलम्ब्य सकारस्य थकारः आदेशः भवति इति ज्ञातवन्तः। तत्रैव थकारादेशे कृते यत्र थकारद्वयम् अथवा थकारः तकारः भवति तत्र झरोझरि सवर्णे इति सूत्रेण लोपस्य प्रसक्तिः अपि अस्माभिः दृष्टा। लोपः वैकल्पिकः, अतः उत्थानम् इति तकार थकार थकार सहितम् एकं रूपम्, उत्थानम् इति तकार थकार सहितम् अपरं रूपम् इति रूपद्वयं सिद्ध्यति। एवमेव उत्स्तम्भनम् उत्स्तम्भनम् इति एकं रूपम्, उत्तम्भनम् इति अपरं रूपम् अपि सिद्ध्यति। स्था धातोः स्तम्भधातोः अन्येषु अपि रूपेषु इदं भवति। उत्थितिः, उत्थीयते इत्यादिषु अपि भवति। अद्य वयं पूर्वसवर्णसन्धेः अपरमेकं सूत्रं पश्यामः, तथैव छत्वसन्धेः नियमं पश्यामः। अग्रिमं सूत्रमस्ति झयोः-अन्यतरस्याम् इति। तत्र उदस्थास्तम्भोः पूर्वस्य इति सूत्रादनन्तरम् इदं सूत्रं पूर्वस्य सवर्णः इति अनुवर्तते।
अतः अनेनापि सूत्रेण पूर्वसवर्णः आदेशः विधीयते। झयः इति पंचमी, हः इति षष्ठी। पूर्वस्य सवर्णः आदेशः अन्यतरस्याम् इति अत्रापि अस्ति। वस्तुतः इतः एव अन्यतरस्याम् इति अग्रेपि अनुवर्तते। झरोझरि सवर्णे इत्यत्रापि इदमेव अनुवर्तते। झयः इति पंचमी, अतः तस्मादित्युत्तरस्य झयः परस्य हः नाम हकारस्य स्थाने पूर्वसवर्णः भवति, विकल्पेन भवति। झयः परस्य हस्य वा पूर्वसवर्णः इति सूत्रार्थः। झै वर्णाः झभन्य इत्यारभ्य कपै पर्यन्तं पूर्वस्य सवर्णः, पूर्वं यः हल् वर्णः अस्ति तस्य सवर्णः। प्रायेण तत्तद्वर्गस्य सर्वे वर्णाः सवर्णाः भवन्ति। तत्र हः इत्युक्तत्वात् हकारस्य सदृशतमः आदेशः भवति। तत्र लघुकौमुद्यां दीयते। नादस्य घोषस्य संवारस्य महाप्राणस्य तादृशः वर्गचतुर्थः। पूर्वं यथा सकारस्य थकारः अन्तरतमः इति अस्माभिः निर्णीतम्, एवमेव अत्रापि बाह्यप्रयत्नसाम्यम् आश्रित्य वर्गचतुर्थः आदेशः इति निर्धार्यते। तत् कथम् इति पश्यामः। तत्र स्थानी अस्ति हकारः, हः, हकारस्य स्थाने आदेशः। आदेशाः पूर्वं यः वर्णः अस्ति तस्य सवर्णाः। उदाहरणार्थम् अत्र आदौ वाग्घरिः इति उदाहरणं स्वीक्रियते। तत्र गकारः अस्ति, तस्य सवर्णाः इति चेत् क ख ग घ ङ एवं पञ्च भवन्ति। यस्य कस्यापि वर्गस्य पञ्चवर्णाः अत्र पूर्वसवर्णः इत्यनेन प्राप्नुवन्ति। तत्र यथा पूर्वं दृष्टं तत्र स्थानसाम्यं भवति। सर्वेषां पञ्चानामपि समानं स्थानं भवति। आभ्यन्तरप्रयत्नः अपि सर्वदा स्पृष्टः प्रयत्नः एव भवति। बाह्यप्रयत्नान् पश्यामः चेत् हकारस्य संवारनादघोषमहाप्राणाः प्रयत्नाः। हकारस्य सकारस्य अयमेव भेदः। उभौ अपि महाप्राणौ एव, किन्तु सकारः विवारश्वास अघोष रूप प्रयत्नयुक्तः, अयं तु संवारनादघोष प्रयत्नयुक्तः। तथा वयं वर्गीयव्यञ्जनेषु पश्यामः चेत् सर्वदापि वर्गस्य चतुर्थः वर्णः, the fourth column is always संवारनादघोष महाप्राण। झ भ घ ढ ध इति पञ्चापि वर्णाः वर्गचतुर्थाः हकारेण अन्तरतमाः अत्यन्तं सदृशाः भवन्ति। अतः हकारस्य स्थाने तस्यैव वर्गस्य नाम पूर्वं यः वर्णः अस्ति तस्यैव वर्गस्य चतुर्थः वर्णः आदेशः भवति अनेन सूत्रेण। हकारः हः कीदृशस्य झयः परस्य हस्य पूर्वसवर्णः आदेशः इति नियमः। उदाहरणं पश्यामः। वाग्हरिः, तत्र वाक् हरिः इति स्थिते झलाञ्जशोन्ते इत्यनेन जष्ट्वे कृते वाग्हरिः इत्यस्ति। तत्र गकारः झै वर्णः, तस्मात् परः हकारः अस्ति, तस्य स्थाने घकारः। गकारः तस्यैव वर्गस्य चतुर्थः घकारः आदेशः भवति। गकारात् परस्य हकारस्य घकारादेशः विकल्पेन भवति। वाग्घरिः इति रूपम्। विकल्पेन आदेशः यदा तु नास्ति, घकारादेशः नास्ति, तदा तु हकारस्यैव श्रवणं भवति वाग्हरिः।
उच्चारणे भेदः अस्ति। वाग्घरिः वाघरिः, एकत्र हकारः अपरत्र घकारः श्रूयते। रूपद्वयमपि साधु। अत्रैव पूर्णां प्रक्रियां पश्यामः चेत् आदौ झलाञ्जषोन्ते इत्यनेन ककारस्य गकारः, ततः झयोहोन्यतरस्याम् इति हकारस्य घकारः, रूपद्वयं साधु। अन्यतरस्याम् इति पूर्वत्र अपि दृष्टम्। अन्यतरस्याम् अवस्थायां, वस्तुतः अन्यतरस्याम् इति स्त्रीलिङ्गे सप्तमी एकवचनं, यथा स्वस्यां तस्याम् इति भवति सर्वनामसंज्ञकः शब्दः। अन्यतरस्याम्, अन्यतर means in one of two. So like the tarap and tamup, this is not a tarabanta, but still it means one of two. Anyatama shabdasya bahushu ekah ityarthah, अन्यतर शब्दस्य द्वयोरेकः इत्यर्थः। एवं च अत्र संभावनाद्वयम् अस्ति, तत्र एकस्याम् अन्यतरस्याम् in one of the two cases इत्यर्थः। पूर्वसवर्णः भवति, अन्यत्र न भवति इत्यतः यथा गतवर्गेऽपि उक्तं वा विभाषा अन्यतरस्याम् इति त्रयमपि समानार्थकं व्याकरणे। तत्र विकल्पद्वयं भवति। एकस्मिन् पक्षे अस्य सूत्रस्य प्रवृत्तिः भवति, अपरस्मिन् पक्षे अस्य प्रवृत्तिः न भवति इत्यर्थः। बहुत्र दृष्टं, सर्वत्र विभाषा गोः इत्यत्र एकस्मिन् पक्षे प्रकृतिभावः, अन्यस्मिन् पक्षे प्रकृतिभावः नास्ति, अन्यत् किमपि भवितुमर्हति, इदं सूत्रं न प्रवर्तते इत्यर्थः। एवमेव अत्रापि भवति। यरोनुनासिके अनुनासिको वा इत्यत्र वा शब्दः प्रयुक्तः। अत्र झयोहोन्यतरस्याम् इत्यत्र अन्यतरस्याम् इति शब्दः दृश्यते। सम्प्रदायानुगुणं तत्र भेदः नास्ति, सर्वत्रापि रूपद्वय सिद्धिः एव प्रयोजनम् इति तात्पर्यम्। Va vibhasha anyatarasyam are synonymous. So somebody is asking to explain again. There is nothing, it just means optionally. There are two options. In one of the cases you have the sutra applying, in another case you don't have. That is what is exactly meant by anyatarasyam, but there is no difference. Any of these three terms, va or vibhasha or anyatarasyam, being used in a sutra mean that whatever is being told by the sutra is not a compulsory transformation, it is optional. So these are called vikalpa, vaikalpika sutrani. Other sandhis are not. For example, Shchutva sandhi is not a optional choice. You can say that there is no samhita and then avoid the sandhi. But if there is samhita, for example, within a samasa, if there is the option of doing Shchutva sandhi, you have to do it. You don't have a choice whether to do it or not, because the sandhi is compulsory. Similarly, within a samasa, if you have, like say, Sudhyupasyah, yen sandhi will happen. You cannot say that you will keep them separate. As long as there is samhita, the sandhi is compulsory. But these sutras where Panini himself has given an option by saying va vibhasha or anyatarasyam, even within a samhita, say this is a samasa. Samasa means samhita is compulsory. Even within a samhita, the change to ghakara is optional. So both forms are correct. Vagharihi and vagharihi. अग्रे अन्यानि कानिचन उदाहरणानि पश्यामः। शश हयाः इत्यस्ति। तत्र झलाञ्जषोन्ते इत्यनेन जष्ट्वे कृते षड् हयाः। इदानीं डकारात् परस्य हकारस्य टवर्गचतुर्थः ढकारः
आदेशः भवति षड्ढयाः इति एकं रूपं। यदा तु पूर्वसवर्णः न क्रियते तदा षड्ढयाः इत्यपि साधु। षड्ढयाः षड्ढयाः इति रूपद्वयं भवति। समानरीत्या अच् प्लस हलौ, तत्र चकारस्य जष्ट्वे कृते अज् हलौ इति भवति। ततः झयोहोन्यतरस्याम् इत्यनेन हकारस्य झकारः, पूर्वं यः वर्णः अस्ति तस्यैव वर्गस्य चतुर्थः इति तात्पर्यम्। अतः अज्झलौ अज्झलौ इति रूपद्वयं सिद्ध्यति। नाज्झलौ इति एकं सूत्रमस्ति, दशमं सूत्रं प्रथमपादे, तत्र अज् हलौ इति छेदः। तद् हितम् इत्यत्र दकारात् परस्य हकारस्य धकारः आदेशः भवति तद्धितम् इति। यदा तु आदेशः न क्रियते तद्हितम् इत्यपि साधु। तद्धितं तद्हितम् इति उभयं भवति। इदं पूर्वसवर्णसन्धेः द्वितीयं सूत्रम्। उदस्थास्तम्भोः पूर्वस्य इति तु किञ्चित् न्यूनं दृश्यते, यतोहि तत्र धातुद्वयम् एव भवति। स्था स्तम्भ, पूर्वमपि केवलम् उद् इत्येव शब्दः भवेत् इति नियमः अस्ति। झयोहोन्यतरस्याम् इत्यत्र तु बहुत्र प्रवर्तते, यतः यः कोऽपि झैवर्णः यः कोऽपि अकाराद् आरभ्यमाणः वर्णः अस्ति चेत् इदं भवति, प्रवर्तते इदं सूत्रम्। सत्यम्। ऊकालोज्ह्रस्वदीर्घप्लुतः, तत्रापि अच् प्लस ह्रस्व इत्यत्र आदौ जष्ट्वे कृते अज् ह्रस्व, ततः हकारस्य झकारादेशे कृते अज्झ्रस्व। ऊकालोज्झ्रस्व दीर्घप्लुतः, तत्रापि झयोहोन्यतरस्याम् इत्यनेन पूर्वसवर्णः कृतः। अत्र तद्धित प्रत्ययाः सत्यं, तद्धित प्रत्ययाः तस्मै हितं तद्धितम् इत्येव तेषां विवरणं दीयते। अर्थः विशेष्य, I mean, the name is there, it's not like an anvartha nama. They say that which benefits the prayogas by allowing us to extend the quality of prayogas. Instead of saying, say, Pandoho Putraha, you can say Pandavaha, and so on. So that may be a reason, but Tadhita Pratyaya is basically a samgya, an adhikara. So Tadhitaha iti adhikaraha asti, tasmin adhikare ye shabdaha patitaha te sarvepi Tadhita Pratyayaha. Kimartham tesham Tadhita Pratyayaha iti nama ityatra idameva karanam iti na. It is just a set where he has to give a name which he has given a name. Kintu evam vadanti tasmai hitam iti tatra samasah asti. Prayogartham hitakarinah pratyayah iti samanyatah uchyate. Tavadev. अग्रे गच्छामः। अग्रिमः सन्धिः छत्वसन्धिः। षष्ठोटी इति सूत्रं क्रमशः एव तत्र स्वीक्रियते। झयोहोन्यतरस्याम् इत्यनन्तरं षष्ठोटी इति झयः इति अनुवर्तते, अन्यतरस्याम् इत्यपि अनुवर्तते। झयः इति पञ्चमी, शः इति षष्ठी, छः इति प्रथमा। तत्र व्याख्यानम् आश्रित्य एव अस्माभिः इदं ज्ञातव्यं। शः इति षष्ठी किमर्थं, छः इति प्रथमा किमर्थम् इति न प्रष्टव्यं। भवितुमर्हति, छः इति षष्ठी भवितुमर्हति, शः इति प्रथमा अपि भवितुमर्हति,
किन्तु व्याख्यानम् आश्रित्य एव अस्माभिः सूत्राणाम् अवगमनं प्राप्तव्यं भवति. सो शः अकारान्तत्वेन उक्तमस्ति, रामः इतिवत् शः, क्षम्यतां, छः इत्यत्र रामः इतिवत् छ इति अकारान्तत्वेन वर्णः उपयुक्तः अस्ति. शः इत्यत्र तु श इति हलन्तत्वेन उपयुक्ते, तत्र दिशः, दिशोः, दिशाम् इतिवत् अत्र शः इति षष्ठी भवति. सो झयः परस्य शस्य छः वा स्यात् अटि इति सूत्रार्थः. अत एव सूत्रार्थे स्पष्टतया शस्य इति दीयते. सो शस्य इत्यत्र षष्ठी एव इत्यत्र न कश्चित् सन्देहः. झयः परस्य शस्य शकारस्य छः छकारादेशः विकल्पेन भवति अटि परे. इदं तु ज्ञायते. झै प्रत्याहारः, अट् इत्यपि प्रत्याहारः, अच् वर्णाः हयवरट् पर्यन्तमपि अट् प्रत्याहारे अन्तर्भवति. तत्र इदानीं सूत्रक्रमविषये लघुसिद्धान्तकौमुद्याम् अधुना एव स्पष्टं दीयते. एतावता तु आरम्भिकस्तरे सर्वाणि हल्सन्धिसूत्राणि पृथक् पृथक् कृत्वा कथं क्रमः अनुसर्तव्यः इति इदानीं सः वदति. तद् शिवः इत्यत्र दस्यश्चुत्वेन जकारे कृते खरिचेति जकारस्य चकारः. एवं च श्चुत्वं चर्त्वं कृत्वा ततः छत्वं क्रियते. प्रक्रिया तु अस्माभिः ज्ञायते, अतः अत्र क्लेशः न स्यात्. तद् शिवः इत्यस्ति. झलाञ्जशोन्ते इति तु भवत्येव. स्तोश्चुनाश्चुः इति दकारस्य शकारे परे जकारादेशः, तज् शिवः. इदानीं खरिच इत्यनेन जकारस्य चकारादेशः, तच् शिवः. इदानीम् अस्माभिः शः शकारस्य स्थाने कीदृशस्य, झयः परस्य शस्य अटि परे. सो शकारात् पूर्वं झै वर्णः भवेत्, परम् अट् वर्णः भवेत्. तदा शकारस्य स्थाने छकारः आदेशः भवति. तच् शिवः इति स्थिते चकारः झै वर्णः, ततः परः शकारः, शकारात् परतः अट् वर्णः नाम इकारः अस्ति. इदानीं शकारस्य स्थाने छकारः क्रियते. तच् छ इवः, तच्छिवः इति एकं रूपं. यदा तु छत्वं न क्रियते, इदमपि अन्यतरस्याम् इत्येव अनुवर्तते अस्मिन् सूत्रे. अतः छत्वं न क्रियते चेत् तच्छिवः इत्यपि साधु. रूपद्वयं भवति, तच्छिवः तच् शिवः इति. अत्र वयं नित्यस्य विकल्पस्य भेदं द्रष्टुं शक्नुमः. एतेषु चतुर्षु सूत्रेषु जष्ट्वं नित्यं भवति, श्चुत्वं नित्यं भवति, चर्त्वं नित्यं भवति. You cannot stop or take a fork at any of these sutras. All these three are nitya sutras. षष्ठोटि इत्यत्र एव विकल्पः दीयते. अतः क्रियते चेत् तच्छिवः, नो चेत् तच् शिवः इत्येव. तज् शिवः इति असाधुरूपं, तद् शिवः इत्यपि असाधुरूपं. You cannot take a fork anywhere else except where there is an optional sutra. So Shashchoti is optional. So if this step doesn't happen, so you can only say for example, I will not do this because this is optional. Then you can stop here and say Tach Shivaha iti sadhu rupam.
पुनः गतपरीक्षायामपि यदा प्रश्नः आसीत् सर्वाणि साधुरूपाणि इत्युक्ते अन्ते प्रयोगार्थं यत् साधुरूपं भवति तदेव साधु, idam na sadhu rupam. Even though these are seen as intermediary steps in prakriya, these are not valid forms. Only two forms are valid in this context. One is tat shivaha and the other is tat shivaha. Idam tu etavata spashtam syat sutra sankhya kramena eva sutranam pravrittihi tripadyam. अत्र अन्यस्यापि प्रश्नस्य उत्तरं दातुमिच्छामि। बहुभिः तत्र प्रश्नः कृतः, यत्र सन्धिं विभजत इति प्रश्नः दीयते गृहकार्ये सर्वत्र, तत्रापि किमर्थम् अनेनैव क्रमेण उत्तराणि दीयन्ते, किमर्थं रिवर्स् क्रमेण उत्तराणि न दीयन्ते इति पृष्टम्। वस्तुतः प्रथमवर्गे एव मया उत्तरमपि दत्तम्। त्रिपाद्यां सूत्रसंख्या सूत्रक्रमः इति अत्यन्तं मुख्यः भवति. It is possible to start from here and go back in the reverse order, but it will cause a lot of confusion because you will not be able to remember the sutra numbers or their order. Okay, so I would very seriously recommend to follow a single order, which is the order of the Tripadi. It doesn't matter if you don't remember the exact numbers. If you practice enough, you will remember the Jashtva, Shchutva, Chartva, Chatva apply in that order. That is the reason for giving the practice exercises. You should remember that, okay, Shchutva comes before Chartva, Chartva comes before Chatva. Of course, if you do the Maukhika Abhyasa, tatrapi tasyapi idameva prayojanam. Sutra kramaha manasi tishthet, sutrani anenaiva kramena lekhaniyani. So if you write in the forward order once and the reverse order for other exercises, you will get confused. That is the reason in all answers I am not giving any reverse order for this. So by now you should be able to guess. I mean, looking at Tat Shivaha and guessing that it is Tad Shivaha is nothing big. We assume that you all know that. Here we are only trying to see the Paninian way of deriving these forms, and so it is advisable to stick to the order of the sutras. If you are very comfortable and if you feel you can go the reverse order without getting confused anywhere, you are welcome to do it. So I got multiple queries about it, so I just wanted to clarify that. So the sutras can go in reverse order also. Sutras never go in reverse order. See, Paninian system is for deriving words starting from the base. That is, you start from the whatever is the smallest term you get, say the Prakriti and Pratyaya, and you always go in the forward order. It is a generative way of applying it. So always the forward order is what is followed by the sutras. So while resolving splitting sandhi, the thing is, when we are studying some text, we have to look at it the reverse way because we need to understand it. We have ready forms, we need to see where it is coming from. So in that sense, it is possible to understand them in a reverse order also, which is what we did in Swara Sandhis, where I just wanted to show that you can do it in both ways. But because of the Tripadi constraints, it is recommended to go in the forward order. Okay, so we will see some other examples. So Sat Shastram. So again, Jhalam Jashonte Ityanena Takarasya Dakaradeshaha Sad Shastram. Stoshchunashchuhu Ityanena Shchutvam Saj Shastram. Kharicha Ityanena Chartve Sach Shastram. Idanim Chakarat Parasya Shakarasya Sthane Chakaradeshaha. Atra Savarnyam Drashtavyam Nasti, because you are not given a choice.
कदा स्थानेन्तरतमः इति उपयुज्यते यत्र बहूनाम् आदेशानां प्रसक्तिः अस्ति तत्रैव। अत्र तु केवलं छकारः एव आदेशत्वेन दत्तः। अत्र अन्यत् किमपि चिन्तनीयं नास्ति। पूर्वं यः कोऽपि वर्णः भवतु, यस्य कस्यापि वर्गस्य वर्णः शकारस्य स्थाने छकारः एव आदेशः भवति। अन्य वर्गद्वितीयः आदेशः इत्यर्थः न अस्य सूत्रस्य। छकारः एव आदेशः सर्वदापि, शस्य छः इत्येव। अतः सच्छास्त्रम् इति एकं रूपम्, अन्यथा सच् शास्त्रम् इति भवति। सच्छास्त्रम् सच् शास्त्रम्। वाक् शरः, अत्र जष्ट्वं भवति, वाग् शरः। श्चुत्वस्य प्रसक्तिः नास्ति, यतोहि अत्र स्तु नास्ति, केवलं चर्त्वं। वाक् शरः। इदानीं शकारस्य स्थाने छकारे वाक् छरः, वाक्छरः, वाक्शरः इति रूपद्वयम्। दिस् इस् नाट् क्ष, एवं लेखितुं न शक्यते। क्ष इत्यत्र मूर्धन्य षकारः भवति, अत्र तु तालव्य षकारः वाक्शरः इत्येव साधु। अत्र एकं वार्तिकम् अस्ति। छत्वम् अमीति वाच्यम् इति वार्तिकम्। सूत्रे किमुच्यते सूत्रकारेण? शः छः अटि छकारात् परतः विद्यमानः वर्णः अट् वर्णः भवति चेत् छत्वं भवति इति सूत्रकारेण उक्तम्। किन्तु वार्तिककारेण उच्यते छत्वम् अमि इति वाच्यम्। अट् प्रत्याहारापेक्षया अम् प्रत्याहारः अत्र उपयोक्तुं शक्यते। अट् इति हयवरट् पर्यन्तं गच्छति, अम् इति तु हयवरट् लण् न्यामाङाणानम् इत्येतत् पर्यन्तमपि गच्छति। शकारात् अमि परे, सो अटासः अन्ये केचन वर्णाः सन्ति चेदपि छत्वं भवति इति वार्तिककारेण बोध्यते। उदाहरणं तद् श्लोकेन इत्यस्ति। अत्र किमस्ति तद् श्लोकेन इत्यत्र? दकारः झैवर्णः अस्ति, तत्र शकारः अस्ति, शकारात् अनन्तरं लकारः अस्ति। केवलं षष्ठोटि इति अट् पर्यन्तमेव स्वीकुर्मः चेत् अत्र छत्वं न भवति, यतोहि लकारः अट् वर्णः नास्ति। अतः वार्तिककारेण अमि अम् पर्यन्तमपि एक्स्टेन्शन् क्रियते, अतः लकारे परे अपि छत्वं भवति। तच्छ्लोकेन इति एकं रूपं, तच्छ्लोकेन इति अपरं रूपम्। अत्रापि समानं, जष्ट्वं श्चुत्वं चर्त्वं कृत्वा ततः छत्वं क्रियते। एवमेव तद् श्मश्रु, अत्रापि शकारात् अनन्तरं मकारः अस्ति। सो मकारः अपि अटि नान्तर्भवति, किन्तु अमि अन्तर्भवति, अतः तत्रापि छत्वं भवति। तच्छ्मश्रु तच्छ्मश्रु इति। एवं च वार्तिककारेण अटि इत्यस्य स्थाने किञ्चित् परिष्कारः क्रियते। अमि परतः षष्ठोमि इति सूत्रं भवेत् इति वार्तिककारस्य तात्पर्यम्। अमि परे झयः परस्य शस्य अमि परे छकारादेशः भवति। अस्य कारणं किम्? कारणं तु तदेव, तच्छ्लोकेन तच्छ्मश्रु इत्यादि प्रयोगाः भाषायां दृश्यन्ते, तेषामपि साधुत्वं साधनीयं व्याकरणेन, तदर्थं वार्तिककारेण परिष्कारः कृतः। Was it due to a change in language over time?
न जानीमः भवितुमर्हति कैश्चिदुच्यते पाणिनेः अनन्तरं वार्तिककारस्य कालात् पूर्वं भाषायां यदि परिवर्तनम् आसीत् तेषां सङ्ग्रहणार्थं वार्तिकानि विरचितानि इति कैश्चिदुच्यन्ते भवितुमर्हति. We don't see a written record of these things, so what we can take are all logical guesses. If Ami is in the Vartika, then why instead of Ati in the Sutra, Ami itself is not used? That is what, see, if whatever Vartikakara had said was already told by the Sutrakara, we wouldn't have Vartikas. So Vartikakara is making or suggesting some corrections in the sutras. Actually, he suggests many more corrections, most of which are rejected by the Bhashyakara, but some of them are valid and they are accepted. You can either say Panini didn't know it or he forgot to include them is one choice. You can either say that, or you can say maybe the language changed by the time of Vartikakara and therefore he used those rules to bring in to the Paninian fold those extra prayogas. So as I said, any such explanation is basically guesswork. So if Panini forgot, can it not be modified now? It depends. You can modify it, but will anybody listen to it is the question. See, there is a parampara. When we say Panini, it is not Panini. That is why we start with Munitraya. Vakyakaram, Vararuchim, Bhashyakaram, Patanjalim, Paninim, Sutrakaram cha. For our Vyakarana, even though we say Paniniya Vyakarana, what is Pramana is always Munitraya. It is never the sutras alone. So there are certain approaches where they take only the sutras and separate it out from the Vartika and the Bhashya and try to analyze only the sutras in standalone. That is not the approach of our tradition. For us, what Panini said, what Vartikakara said, what the Bhashyakara said, all of it put together is Vyakarana. And our attempt is to understand that as a whole. We do not make a distinction and say, actually we say Uttarottaram Muninam Pramanyam. Among the three, Panini, Vartikakara and Patanjali, Uttarottaram Pramanyam. What the later sage said is more authentic or more pramana. They were all rishis who had the darshana shakti, and therefore if the Bhashyakara said something, that is treated with the highest authority. Even between Sutra and Vartika, what the Vartikakara said is taken as a higher authority. That is the approach of our tradition and that is how we study Vyakarana. Beyond this, if you want to take a different approach, it's your choice. There are maybe other scholars which all becomes asampradayika. That is the understanding at least we should have. What does sampradaya say and what does going out of sampradaya? It's of course finally it's your choice, but you should be aware of the choice that you are making and you cannot put your interpretations onto the shastra. Whenever you are saying, you can say, okay, Panini says this, I don't believe, or Vartikakara says this, I don't agree. Actually, as we go deeper into the Shastra, we do see it is not that the Shastra prevents such thinking. If that was the case, we wouldn't have had 2500 years of a rich tradition. Whenever you go into any commentary, you find a lot of such arguments, why, and why. But the approach is always not to oppose or object. It is just vade jayate tattva bodha. So first attempt should be to try to understand what they are saying. In the next step, as we study multiple commentaries, as we go deeper, we will find lot more to think and understand. Okay. So okay, coming back to some of the more specific questions. Both the rupas are sadhu rupas, is it? Yes,
In all, in chatva, tachlokena, tachlokena, tachmashru, iti rupadvayam api sadhu. In tachlokena, chakara is not halant. Sarvatra chakaraha halantaha eva. Kripaya avagachantu. Sutre chaha iti diyate chedapi sarvatrapi आदेशः हलन्तः एव केवलं छकारः एव आदेशः न तु छ अ छ इति आदेशः कुत्रापि नास्ति तत्र वर्णनिर्देशः पाणिनिना कदाचित् उच्चारणार्थम् अकारस्य योजनेन क्रियते कदाचित् केवलस्य व्यञ्जनस्य क्रियते आदेशः तु सर्वत्र केवल छकारः एव तत्र अकारः नास्ति श केवल शकारस्य स्थाने केवल छकारः एव आदेशः कुत्रापि अकारः नास्ति तच्छिवः तच्छ्लोकेन सर्वत्रापि स एव आदेशः प्रश्नः तत्र अग्रे विद्यमानः अट्वर्णः निमित्तं भवति न तु सन्धौ सः भागं गृह्णाति अग्रे अट्वर्णः अस्ति अम् वर्णः अस्ति चेदपि सन्धिः भवति इति वार्तिकेन उच्यते समासे अपि रूपद्वयम् अपि साधुः वा आम् निश्चयेन साधु समासे एते सर्वेपि समासस्यैव उदाहरणानि समासे अपि रूपद्वयम् अपि साधु सूत्रमेव वैकल्पिकमस्ति अतः अस्तु अत्र अद्य अनेन समापयामः अग्रे इतोपि केचन सन्धयः एव सन्ति वर्गद्वये वर्गत्रये वा अयम् अध्यायः समाप्तिमेति येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्